अभ्यासं कुर्मः। नृत्तावसाने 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 पञ्चवारं नृत्तावसाने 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 सेकेंड वर्ड नटराजराजो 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 पंचवारं नटराजराजो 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 टुगेदर 5 times नृत्तावसाने नटराजराजो नृत्तावसाने नटराजराजो नृत्तावसाने नटराजराजो नृत्तावसाने नटराजराजो नृत्तावसाने नटराजराजो देन ननादढक्कां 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 पञ्चवारं ननादढक्कां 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 नवपञ्चवारं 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 पञ्चवारं नवपञ्चवारं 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 now combine those two words पञ्चवारं ननादढक्कां नवपञ्चवारं ननादढक्कां नवपञ्चवारं ननादढक्कां नवपञ्चवारं ननादढक्कां नवपञ्चवारं ननादढक्कां नवपञ्चवारं now the whole sentence नृत्तावसाने नटराजराजो ननादढक्कां नवपञ्चवारं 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 उद्धर्तुकामस् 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 पञ्चवारम् उद्धर्तुकामस् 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 सनकादिसिद्धान् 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 पञ्चवारं सनकादिसिद्धान् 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 now combine these two words उद्धर्तुकामः सनकादिसिद्धान् उद्धर्तुकामः सनकादिसिद्धान् उद्धर्तुकामः सनकादिसिद्धान् उद्धर्तुकामः सनकादिसिद्धान् उद्धर्तुकामः सनकादिसिद्धान् then comes एतद्विमर्शे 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 पञ्चवारम् एतद्विमर्शे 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 शिवसूत्रजालं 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 पञ्चवारं
एतद्विमर्शे शिवसूत्रजालम् एतद्विमर्शे शिवसूत्रजालम् एतद्विमर्शे शिवसूत्रजालम् एतद्विमर्शे शिवसूत्रजालम् एतद्विमर्शे शिवसूत्रजालम्. Now combine the Sanakadi Siddhan etadvimarshe. When you combine those two, Sanakadi Siddhan etadvimarshe. Sanakadi Siddhan etadvimarshe. Sanakadi Siddhan etadvimarshe. Sanakadi Siddhan etadvimarshe. Now the whole line. उद्धर्तु कामः सनकादिसिद्धानि तद्विमर्शे शिवसूत्रजालम् उद्धर्तु कामः सनकादिसिद्धानि तद्विमर्शे शिवसूत्रजालम् उद्धर्तु कामः सनकादिसिद्धानि तद्विमर्शे शिवसूत्रजालम्. Now the whole shloka. Panchavaram. नृत्तावसाने नटराजराजो ननादढक्कां नवपञ्चवारम् उद्धर्तु कामः सनकादिसिद्धानि तद्विमर्शे शिवसूत्रजालम् उद्धर्तु कामः सनकादिसिद्धानि तद्विमर्शे शिवसूत्रजालम् नृत्तावसाने नटराजराजो ननादढक्कां नवपञ्चवारम् उद्धर्तु कामः सनकादिसिद्धानि तद्विमर्शे शिवसूत्रजालम् उद्धर्तु कामः सनकादिसिद्धानि तद्विमर्शे शिवसूत्रजालम् नृत्तावसाने नटराजराजो ननादढक्कां नवपञ्चवारम् उद्धर्तु कामः सनकादिसिद्धानि तद्विमर्शे शिवसूत्रजालम् उद्धर्तु कामः सनकादिसिद्धानि तद्विमर्शे शिवसूत्रजालम् नृत्तावसाने नटराजराजो ननादढक्कां नवपञ्चवारम् उद्धर्तु कामः सनकादिसिद्धानि तद्विमर्शे शिवसूत्रजालम् उद्धर्तु कामः सनकादिसिद्धानि तद्विमर्शे शिवसूत्रजालम् नृत्तावसाने नटराजराजो ननादढक्कां नवपञ्चवारम् उद्धर्तु कामः सनकादिसिद्धानि तद्विमर्शे शिवसूत्रजालम् उद्धर्तु कामः सनकादिसिद्धानि तद्विमर्शे शिवसूत्रजालम्